आज के बाद आपका शत्रु बर्बाद हो जाएगा और आपके जीवन में खुशियां लाएगा भक्तों, क्योंकि नवरात्रि का पावन पर्व देवी माँ की उपासना का सबसे बड़ा अवसर होता है। कहते हैं कि इस अवधि में जो साधक श्रद्धा और विश्वास से 9 दिनों तक माँ दुर्गा के 9 रूपों की पूजा करता है, उसके जीवन से न केवल संकट दूर होते हैं, बल्कि उसे अचानक से शुभ लाभ के साथ अच्छे समाचार और अचानक सफलता मिलने लगती है। भक्तों, आज चैत्र नवरात्रि का पहला दिन है और इस दिन माता शैलपुत्री की पूजा करने से अखंड सौभाग्य लाभ की प्राप्ति होती है। पर्वतराज हिमावन की पुत्री होने के कारण इन्हें शैलपुत्री कहा जाता है। इनके हाथों में त्रिशूल और कमल सुशोभित हैं और इनका वाहन वृषभ यानी बैल है। देवी भगवत पुराण में वर्णित कथा के अनुसार प्रजापति दक्ष ने एक भव्य यज्ञ का आयोजन किया, लेकिन उसमें भगवान शिव और अपनी पुत्री सती को आमंत्रित नहीं किया था। जब देवी सती वहां पहुंची और भगवान शिव का अपमान देखा, तो उन्होंने आक्रोश में यज्ञ कुंड में ही अपना प्राण त्याग दिया। इस घटना से भगवान शिव अत्यंत ही क्रोधित हुए और दक्ष का वध कर दिया। तत्पश्चात देवी सती ने पुनः हिमालय के घर जन्म लिया और शैलपुत्री नाम से प्रसिद्ध हुई। आगे चलकर कठोर तपस्या कर उन्होंने पुनः भगवान शिवजी को अपने पति के रूप में प्राप्त किया। माँ शैलपुत्री को खीर और रबड़ी का भोग विशेष प्रिय है। इन्हें अर्पित करने से घर में सुख शांति का वास होता है और जीवन से भय, संकट व रोग दूर हो जाते हैं। साथ ही यदि कोई साधक इस मंत्र का प्रतिदिन 108 बार जाप करता है, तो उसके शत्रु के घर अकस्मात ही असीम पीड़ा, रोग व्याधि और कष्ट प्रवेश करने लगती है और साधक को असीम मानसिक शांति, ग्रह दोषों से मुक्ति मिलती है, जीवन से बाधा अचानक दूर हो जाते हैं। कहते हैं, आज के दिन इसे शुरू से अंत तक यदि 108 बार चलाकर सुन लिया जाए, तो तत्काल लाभ प्राप्त होते हैं। कहते हैं, जो साधक मंत्र जाप करने में असमर्थ है, यदि वे केवल इसे अपने मोबाइल फोन में 108 बार चलाकर सुन लेता है, तो उसे मंत्र जाप के समान ही लाभ प्राप्त होगा। जीवन से दुख और कष्ट समाप्त होकर सुख, समृद्धि और सौभाग्य का अचानक आगमन होगा और शत्रु के घर मातम छाएगा। भक्तों, अगर आप इससे भी ज्यादा कर सके तो अति शीघ्र फल प्राप्त होंगे। तो चलिए, इस मंत्र का श्रवण कर लेते हैं। ॐ शं शैलपुत्रे देव्यै नमः। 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 शं शैलपुत्रे देव्यै नमः। ॐ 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 शं शैलपुत्रे देव्यै नमः।